पातालुमे तस्य हि पादमूलं पठन्ति पाशं प्रपदे रसातलं महातलं विश्वसजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वे जानुनी सुतलं विश्वमूर्तेरुरुद्वयं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्तलं नाभिसरो गृह्णन्ति उरः स्थलं ज्योतिरनीकुमस्य ग्रीवामहर्वदनं वैजनोषे तपोरराटिं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्षणः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशा श्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोस्य गन्धो मुखमग्निरिद्धः द्योरक्षिणी चक्षुरभूत्पतङ्गः पश्माणि विष्णोरहिनी उभे च तद्भ्रू विजम्भ्रः परमेष्टधिष्णयमापोषतालुरस एव जिह्वा छन्दस्यनन्तस्य शिरो गृह्णन्ति नष्टायमस्नेहकला द्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरो ष्टोधर एव लोभो धर्मस्तनो धर्मपथोस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुच्छिसमुद्रा गिरियोस्तिसङ्घाः नद्योशनाड्योऽथ तनूरुहाणि महीरुहा विश्वतनोर्नपेन्द्र अनन्तवीर्यः स्वसितं मातरीश्वा गतिर्वयः कर्मगुणप्रवाह ईशस्य केशान् विदुरुम्बुवाहान् वसस्तु सन्ध्यं कुरु वर्यभुम्नः अव्यक्तमाहुर्हृदयं मनस्य स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिमहिमा मनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वासुतर्युष्गजानखानि सर्वे मृगाः पशवः शृणुनिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरा स्वरिस्मृतिरसुराणि कविर्यः ब्रह्माननं छत्रभुजो महात्मा विडुरुरङ्गघृषितकृष्णवर्णः नानाविधाभिजगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः ईयानशावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धारतेऽस्मिन् वपुषिस्तविष्टे मनःस्वबुद्धया न्यतोऽस्ति किञ्चित् सर्वधिवृत्यनुभूत सर्व आत्मा यथा स्वप्नजने छितैक तं सत्यमानन्दनिधिं भजेत नान्यत् सज्जेत ते आत्मपातः योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः सुधाम्ना अन्यस्य हस्तचरणश्रवणत्वगाग्नि प्राणान् नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्योर्गुण्यमहदत्यशेषं स्रष्टान्विष्य पुरुषसद्गुणेषु नानेव दारुषविभावसु वद्विभाषि त्वद्दत्तया वयुन एदमचष्ट विश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्गशरणं तव पादमूलम् विस्मरते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वमवाप्य विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोगमिच्छन्ति यत् स्पर्शयं निरये नृणाम् या निर्वतिस्तनुभृतं तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नातमाभूत् किं त्वन्तकाशिलुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहता ममलाशयानां येनाञ्जशोल्बाणं मृगशनं भवाब्धिं
नेशे भवत गुणकथामृतपानुमत्तः तेन स्मरन्ततितरं प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्ग्रहवित्तदाराः ये त्वब्जना भवदीयपदारविन्दसौगन्धलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यग्नगद्विजसदीशपदैवदैत्यमर्त्यादिभिः परिचितं सद्सद्विशेषं रूपं स्थविष्ठमजते महदाद्यनेकं नतः परं परं वेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण ग्रहणं शेते पुमानसुद्रगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुः काञ्चनलोकपद्मगर्भे धुमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान्त्रधीशः यद्बुद्ध्यवस्थितः मखण्डितया सुदृष्टया दृष्ट्वा स्थितावधिमखो व्यतिरिक्तयाशे यस्मिन् विरुद्धगतयो हनिशं पतन्ति विद्यादयो विविधशक्तय अनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्य मानन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्म मासिस्तथानुभजतः पुरुषार्थमूर्ते अप्येवमर्य भगवान् परिपाति दीनान् वा सेव्यवत् शकमनुग्रहकातरोऽस्मान् नमस्ते पुरुषं त्वमादिमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितं मायाजौनिकाच्छन्नमज्ञाधोक्षमव्ययं न लज्जसे मूढदशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनां मलात्मनां भक्तियोगविधानार्थं कथं पश्येमे स्त्रिया कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रे यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरं सुचार्विता विमोचिताहं शशात्मजा विभूतैव नाथेन मुहुर्विपद्गणाद्विषान् महाग्ने पुरुषाद् दर्शनात् सत्सभाया वनवासकृच्छतः मृधे मृधेनेकमहारथाश्रितौ द्रोणस्तथा शास्म हरेभिरक्षिताः विपदः सन्तु न शश्वतत्र तत्र जगद्गुरु भवतो दर्शनं यस्याद् पुनर्भवदर्शनं जन्मैश्वर्यसुतश्रीभिरे धमान् मदः पुमान् नैवानता विधातुं वै त्वां किञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमी श्यानमनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चित् भगवंशकीर्षितं तवेह मानसनृणां विडम्बनं न यस्य कश्चित् दैतोऽस्ति कर्हिचित् द्वेषस्य यस्मिन् विस्मामृतेर्नृणां जन्म कर्म च विश्वात्मनस्याकर्तुरात्मनः तिर्यं न शशुयादहसु तदन्त्यविडम्बनं गोप्या ददे त्वयि कृतागशिदां तावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य सा मा विमोहयति भीरपि यद्बिभेति केचिदाहुरजं जातं पुण्डश्लोकस्य कीर्तये यदोऽपि यस्यान्ववाये मलयसेव चन्दनम् अपरे वसुदेवस्य देवक्यं याचितोऽभ्यगात् अजस्तमस्य क्षेमाय वधाय च सुरद्विषां भारावतारणायान्ये भुवो नावयो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवे अस्मिन् क्लिश्यमानानां विद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन श्रवणन्ति गायन्ति गुणन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः तयैव पश्यन्ति चिरेण तावकं
भवप्रवाहो परमं पदमुजमप्यद्यनस्त्वं सुकृते हितप्रभु जिहाससि श्रुतसृहतो नुजीविनः येषां न चान्यद् भवतः पदाम्बुजात् परायणं राजसि योजितांसाम् केवयं नाम रूपाभ्यं यद्वेष पाण्डवाः भवतो दर्शनं यर्षिकाणामिवेशतुः नेयं सोऽभीष्यते तत्र यथेदानीं गदाधर तत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः सुवृद्धाः सुपक्वौषधिविरुधा वनादिनन्दुत्वन्मत्तो हेध्यन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन विश्वमूर्ते स्वकेषु मे स्नेह पाश्मिमं छिन्ति दृढं पाण्डुसुवृषिणीषु त्वयि मे अनन्य विषया मतिर्मधुपते अशकृत रतिमुद्वहता दद्धा गङ्गैवोघमुदन्वति श्रीकृष्ण कृष्ण सख वृष्णदशभावनिधृग राजन्यवंशदहनानपवर्ग वीर गोविन्द गोदिसुरार्तिहरावतार योगेश्वराखिल गुरु भगवन् नमस्ते। इति मतिरूपकल्पिता वितषिणा भगवती शाश्वत पुंगवे विभूमि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुष यद्भवः प्रवाहः त्रिभुवनकमनं तमालवर्णं विकरगौरवराम्बरं दधानि वपुरलककुलाव्रतानुनाब्जं विजयसखेरतिरस्तु मे नवद्य यदि तुरगरजो विधूम्रविश्वकचलुलितसमवारलङ्कृतास्ये मम निशितशरैर्विभिद्यमानस्त्वसि विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखि वचो निशम्य मध्ये निष्पर्योर्बलयोरथं निवेश्य स्थितवती परसैनिकायुरक्षणा हतवती पार्थसखेरतिर्ममास्तु व्यवहृति प्रत्यनामुखं निरीक्ष्य स्वजनवधादिमुखस्य दोषबुद्धया कुमति महरदात्मविद्यया यश्चरणरतिः परमश तस्य मेस्तु स्वनिगममपहाय मतप्रतिज्ञामृतमधिकरतमवप्लुतो रथस्थः तत्रथचरणोऽभ्ययाच्चलदगुरहरिव अन्तु बिमं गतोत्तरीयः सितविशिखहतो विशीर्णदंसः क्षतजपरिप्लुत आततायिनो मे अप्रशभमभिससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथ कुटुम्ब आतत्तोत्रे अधृत हय रश्मिन तच्छ्रिये क्षणीये भगवती रतिरस्तु मे मुमूर्षोर्यमिनिरीच्य हता गता स्वरूपम् ललित गति विलास वल्गुहास प्रणय निरीक्षण कल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन किलयश गोपवधवाः मुनिगणनपवर्षङ्कुलेन्तसदस्य युधिष्ठिर राजसूयेषम् अर्हणमुपपेद ईक्षणीयो मम दृश्यगोचर एष आविरात्मा तमीमहमजं शरीरभाजम् हृदिहृदिष्ठितमात्मकल्पितानां प्रतिदशम्यूनैकधार्कमेकम्